नवग्रहपीडा हरिस्तोत्रम् ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः
उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः
उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः
उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरो महावक्त्रो दीर्घदष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः
उत्पातरूपो जगतां पीडां हरतु मे तमः। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडा हरतु मे रविः। रोहिणीश्च सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृतः सदा वृष्टिकृतवृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाधुतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरो महावक्त्रो दीर्घदृष्टो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। श्रीब्रह्माण्डपुराणोक्तं नवग्रहपीडाहरस्तोत्रम् श्रीनवग्रहाणार्पणमस्तु।